आहुति नमस्ते। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः। कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्त नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाभावो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः स्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपद्रमिवाम्बसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखवशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापम् न चैव सुकृतौ विभुः। अज्ञानेनावृतं ज्ञानम् तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः तेषामादित्यवज्ञानम् प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिम्
ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्देशं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शस्व सत्तात्मा निन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवौ वेगम् स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः ततान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैता यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारयज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। Nice recitation, Mohan. Recited very well. A few clarifications, Mahodaya. Third sloka, third pada. Can you please repeat, Mahodaya? निर्द्वन्द्वो हि महाबाहो. Correct. Correct, Mahodaya. Fifth sloka, first pada. यस्साङ्ख्यैः प्राप्यते स्थानम्. If sound, Mahodaya. After yai, if sound. Yaif. Yeah, if. That was not heard properly. No, okay. 19th sloka, third pada. Third pada. Yes, pada. Nirdosham hi samam. Then you recited, no? You recited as nirdesham. Oh, might have been, yeah. 21st sloka, first pada. Bahyasparsheshva sattatma. Now it is correct. You recited as sparshash.
Spashe, you didn't recite that one. Now it's correct, Mahodaya. Nice recitation. Dhanyavadaha. Namaste, Baini. नमस्ते भगिनी. Can start, Baini. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः. अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्. श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्. यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति. सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते. नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्. पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्. ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा. कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये. युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्. अयुक्तः कामकारेण फले सक्तो निबध्यते. सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वशी. नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्. न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः. न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते. नादत्ते कस्यचित् पापं न चैव सुकृतौ विभुः. अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः. ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम्. तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः. विद्या विनय संपन्ने
ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवौ वेगम् स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तरज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं गृह्णति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। Recited very well, Baini. Excellent recitation. Only two clarifications, Baini. 16th sloka, second pada. ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः. You are saying that Anusura Baini, Yeshan. Yeshan, I should say Yeshan. I'm sorry. 17th sloka, third pada. Can you please repeat, Baini? Third pada. गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः. Gacchantya punaravrittim. Gacchantya you are saying, no? गच्छन्त्य पुनरावृत्तिं. Gacchantya. Otherwise, very nice recitation, Baini. Dhanyavadaha. धन्यवाद भगिनी. Namaste, Srilata Baini. नमस्ते भगिनी. You can start, Baini. आं भगिनी. ॐ श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः. कर्मसन्न्यासयोगः. अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण
पुनर्योगं च संशसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगौ विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न त्वेष्टि न काङ्क्षति निर्द्वन्द्वौ हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलम्। सत् यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम्। अयुक्तकामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वशी। नवद्वारे पुरा देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापं न चैव सुकृतौ विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषान्नाश्रितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं। तद्बुद्धयस्ततात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिनि शुनि चैव स्वपाके च पण्डिता समदर्शिनः। इहैव ते जितैः सर्गाः येषां साम्ये स्थितं मनः। निर्देशां हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः। न प्रहस्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं। स्थिरबुद्धिसमूढाः ब्रह्मविद्ब्रह्मणि स्थितः। बाहस्पर्शेष्वसत्थात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा
सुखमक्षयमश्नुते ये हि सम्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवौ वेगं सयुक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः ततान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं मृषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुर्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा न साभ्यन्तरचारिणौ यदेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदौ सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः ॐ तत्सत् Nice recitation, Baini. धन्यवादः भगिनि First sloka, second pada, can you repeat, Baini? आं भगिनि पुनर्योगञ्च संशसि Shamsasi, Sha. आं भगिनि शंससि अस्तु Second sloka, fourth pada, Baini. आं भगिनि कर्मसन्न्यासात् कर्मयोगो विशिष्यते Now it's karma yoga. Now you are saying, no, when you recited, you said karma yoga. Gau is. ओ अस्तु अस्तु सारी Third sloka, third pada. आं भगिनि निद्वन्द्वो हि महाबाहो Same, nidvandvo you are saying. When you recited nidvandvo, you said. ओ सारी भगिनि अस्तु Eighth sloka. One minute. Eighth sloka, first pada, can you repeat, Vaini? नैव किञ्चित् करोमीति Kinchit, Vaini. It is not kinchit. Ji, it is not ja. It is chi. आम् नैव किञ्चित् करोमीति Okay. Ninth sloka, Vaini. आं भगिनि First pada. प्रलपन् विसृजन् गृह्णन् It is not grihnan. It is grinhan. अस्तु भगिनि प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि 11th sloka, fourth pada. आं भगिनि सङ्गं त्यक्त्वात्म There is शुद्धये one anuswara, Vaini. Sangan in. अस्तु भगिनि सङ्गं त्यक्त्वात्म शुद्धये अस्तु भगिनि 13th sloka, third pada. आं भगिनि नवद्वारे पुरा देहि Pure dehi. अस्तु भगिनि नवद्वारे पुरे देहि 14th sloka, fourth pada. स्वभावस्तु प्रवर्तते Svabhavastu pravartate. There is one ditvam there.
अस्तु भगिनि स्वभावस्तु प्रवर्तते 18th sloka, second pada. आं भगिनि सेकेंड पाद विद् ब्रह्मणे गवि That is हस्तिनि not Brahmane, that is Brahmane. अस्तु भगिनि ब्राह्मणे गवि हस्तिनि 19th sloka, can you please repeat that sloka, Beni? आं भगिनि इहैव तेजितस् इहैव Tairjita, it is not Tejis, that is Tair. इहैव तैर्जितः सर्गाः येषां Sargaha, it is not Sargaha, Sargaha. आं भगिनि इहैव सारी भगिनि इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्देशां हि समं It is not ब्रह्म Nirdesha, it is Nirdosham. निर्दोषम् अस्तु भगिनि निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः Correct. And then 20th sloka, third pada, Beni. आम् स्थिरबुद्धिरसम्मूढः Now it's correct. Now you are saying correct. Earlier is some mudhaha you said. ओ अस्तु भगिनि सारी 22nd sloka, first pada. ये हि सम्पर्शजा भोगाः Samsparshaja. There is अस्तु भगिनि is also there. ये हि संस्पर्शजा भोगाः Correct. 24th sloka, second pada. तथान्तर्ज्योतिरेव यः No, no, Benny, 24th, second. अस्तु भगिनि सेकेंड पद सारी Correct. You please say, Benny, that तथान्तर्ज्योतिरेव यः Jyoti, first ta. आं भगिनि तथान्तर्ज्योतिरेव यः Earlier you said a Jodi, you said that is not the. It's the. Then 27th sloka, first pada. स्पर्शान् कृत्वा बहिर्बाह्यं Bahyam, it is Bahyan. बाह्याम् आम् Yam, it is not him, Yan. आं भगिनि बाह्यान् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुर्चैवान्तरे 29th sloka, first pada. यतेन्द्रियमनो बुद्धिः No, 29th, last sloka, Benny. भोक्तारं यज्ञतपसाम् There is one Anuswara. Bhoktarai tapasam. अस्तु भोक्तारै यज्ञतपसाम् सर्वलोकमहेश्वरम् You keep practicing, Benny. When you practice, these mistakes will get reduced. अस्सां भगिनि थैंक्स भगिनि धन्यवादः धन्यवादः. Namaste, Benny. नमस्ते भगिनी. Please start, Benny. ॐ श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः. कर्मसन्न्यासयोगः. अर्जुन उवाच सन्न्यासन् कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्. श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते.
साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं न योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कृत्वन्न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतौ विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषान्नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पण्डिताः समदर्शिनः इहैव तर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः
शक्नोति हैव यस्तोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवौ वेगम् स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानाम् यतीनायत अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारयज्ञतपसाम् सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। Nice, Veni. You recited very well. Few clarifications, Wendy Baini. Ninth sloka, first pada, can you please repeat, Baini? Yeah. प्रलपन् विसृजन् गृह्णन् Grinhan. Okay. 14th sloka, first pada, Baini. न कर्तृत्वं न कर्माणि Correct. 15th sloka, second pada. न चैव सुकृतौ विभुः। Earlier, no, you missed that vibhuhu, visarga you missed. Okay. 24th sloka, third pada, Baini. स योगी ब्रह्मनिर्वाणम्। No, Baini, that one. Third. Then Please, yes, Baini. Sir, third pada, can you please repeat, Baini? 24th, no? Yes. स योगी ब्रह्मनिर्वाणम्। Sayogi, that the gi is dirgha. Little bit you can elongate, Baini. स योगी ब्रह्मनिर्वाणम्। Correct. 29th sloka, Baini. First pada, can you please repeat, Baini? भोक्तारयज्ञतपसाम्। Tapasam you are saying, no? Yeah, Sam. Okay. भोक्तारयज्ञतपसाम्। Okay. Nice recitation, Baini. Dhanyavadaha. धन्यवाद।